ॐ शिवाय नमः, ॐ शङ्कराय नमः, ॐ महादेवाय नमः, ॐ शम्भवे नमः, ॐ रुद्राय नमः, ॐ हराय नमः, ॐ ईशानाय नमः, ॐ पशुपतये नमः, ॐ नीलकण्ठाय नमः, ॐ त्रिलोचनाय नमः, ॐ त्र्यम्बकाय नमः, ॐ उमापतये नमः, ॐ गिरीशाय नमः, ॐ गिरीश्वराय नमः, ॐ कैलाशपतये नमः, ॐ कैलाशनाथाय नमः, ॐ विश्वनाथाय नमः, ॐ काशी विश्वनाथाय नमः, ॐ गङ्गाधराय नमः, ॐ चन्द्रशेखराय नमः, ॐ जटाधराय नमः, ॐ कर्पदयारिणे नमः, ॐ दिगम्बराय नमः, ॐ भूतनाथाय नमः, ॐ भूतपतये नमः, ॐ भैरवाय नमः, ॐ आशुतोषाय नमः, ॐ भोलेनाथाय नमः, ॐ कृपानिधये नमः, ॐ दयानिधये नमः, ॐ करुणाकराय नमः, ॐ शूलपाणये नमः, ॐ पिनाकिने नमः, ॐ धन्विने नमः, ॐ खड्वङ्गिने नमः, ॐ कपालिने नमः, ॐ नागभूषणाय नमः, ॐ भुजङ्गभूषणाय नमः, ॐ व्योमकेशाय नमः, ॐ मृत्युञ्जयाय नमः, ॐ कालेश्वराय नमः, ॐ कालकालाय नमः, ॐ महाकालाय नमः, ॐ त्रिपुरान्तकाय नमः, ॐ कामरायाय नमः, ॐ अन्धकारसुरसूदनाय नमः, ॐ दक्षयज्ञविनाशकाय नमः, ॐ वीरभद्रप्रियाय नमः, ॐ नटराजाय नमः, ॐ आदियोगिने नमः, ॐ योगेश्वराय नमः, ॐ योगिने नमः, ॐ महायोगिने नमः, ॐ तपस्विने नमः, ॐ सनातनाय नमः, ॐ आनन्दाय नमः, ॐ आनन्दाय नमः, ॐ अव्ययाय नमः, ॐ अच्युताय नमः, ॐ सर्वेश्वराय नमः, ॐ परमेश्वराय नमः, ॐ देवदेवाय नमः, ॐ जगदीश्वराय नमः, ॐ विश्वेश्वराय नमः, ॐ जगत्पतये नमः, ॐ सर्वात्मने नमः, ॐ विश्वरूपाय नमः, ॐ विश्वम्भराय नमः, ॐ सर्वज्ञाय नमः, ॐ सर्वव्यापिने नमः, ॐ सर्वशक्तिमते नमः, ॐ भक्तवत्सलाय नमः, ॐ भक्तप्रियाय नमः, ॐ वरदाय नमः, ॐ अभयप्रदाय नमः, ॐ मङ्गलाय नमः, ॐ शिवप्रियाय नमः, ॐ गौरेशाय नमः, ॐ पार्वतीपते नमः, ॐ उमानाथाय नमः, ॐ स्कन्दप्रीते नमः, ॐ गणनाथाय नमः, ॐ गणेशप्रीते नमः, ॐ गणाधिपाय नमः, ॐ प्रथमनाथाय नमः, ॐ गणाध्यक्षाय नमः, ॐ विश्वभानाय नमः, ॐ वृषाङ्काय नमः, ॐ सोमेश्वराय नमः, ॐ ओंकारस्वरूपाय नमः, ॐ प्रवणारूपाय नमः, ॐ सच्चिदानन्दाय नमः, ॐ चिदम्बराय नमः, ॐ शान्ताय नमः, ॐ शाश्वताय नमः, ॐ निर्मलाय नमः, ॐ निष्कालाय नमः, ॐ सकलाय नमः, ॐ सदाशिवाय नमः, ॐ ईश्वराय नमः, ॐ महेश्वराय नमः, ॐ देवेशाय नमः, ॐ आदिदेवाय नमः, ॐ त्रिलोकेनाथाय नमः, ॐ विश्वपालकाय नमः, ॐ परमात्मने नमः, ॐ कल्याणस्वरूपाय नमः, ॐ श्री शिवाय नमः। हर हर महादेव। ॐ शिवाय नमः, ॐ शङ्कराय नमः, ॐ महादेवाय नमः, ॐ शम्भवे नमः, ॐ रुद्राय नमः, ॐ हराय नमः, ॐ ईशानाय नमः, ॐ पशुपतये नमः, ॐ नीलकण्ठाय नमः, ॐ त्रिलोचनाय नमः, ॐ त्र्यम्बकाय नमः, ॐ उमापतये नमः, ॐ गिरीशाय नमः, ॐ गिरीश्वराय नमः, ॐ कैलाशपतये नमः, ॐ कैलाशनाथाय नमः, ॐ विश्वनाथाय नमः, ॐ काशी विश्वनाथाय नमः, ॐ गङ्गाधराय नमः, ॐ चन्द्रशेखराय नमः, ॐ जटाधराय नमः, ॐ कर्पदयारिणे नमः, ॐ दिगम्बराय नमः, ॐ भूतनाथाय नमः, ॐ भूतपतये नमः, ॐ भैरवाय नमः, ॐ आशुतोषाय नमः, ॐ भोलेनाथाय नमः, ॐ कृपानिधये नमः, ॐ दयानिधये नमः, ॐ करुणाकराय नमः, ॐ शूलपाणये नमः, ॐ पिनाकिने नमः, ॐ धन्विने नमः, ॐ खड्वङ्गिने नमः, ॐ कपालिने नमः, ॐ नागभूषणाय नमः, ॐ भुजङ्गभूषणाय नमः, ॐ व्योमकेशाय नमः, ॐ मृत्युञ्जयाय नमः, ॐ कालेश्वराय नमः, ॐ कालकालाय नमः, ॐ महाकालाय नमः, ॐ त्रिपुरान्तकाय नमः, ॐ कामरायाय नमः, ॐ अन्धकारसुरसूदनाय मधुसूदनाय नमः। ॐ दक्षयज्ञविनाशकाय नमः। ॐ वीरभद्रप्रियाय नमः। ॐ नटराजाय नमः। ॐ आदियोगिने नमः। ॐ योगेश्वराय नमः। ॐ योगिने नमः। ॐ महायोगिने नमः। ॐ तपस्विने नमः। ॐ सनातनाय नमः। ॐ आनन्दाय नमः। ॐ आनन्दाय नमः। ॐ अव्ययाय नमः। ॐ अच्युताय नमः। ॐ सर्वेश्वराय नमः। ॐ परमेश्वराय नमः। ॐ देवदेवाय नमः। ॐ जगदीश्वराय नमः। ॐ विश्वेश्वराय नमः। ॐ जगत्पतये नमः। ॐ सर्वात्मने नमः। ॐ विश्वरूपाय नमः। ॐ विश्वम्भराय नमः। ॐ सर्वज्ञाय नमः। ॐ सर्वव्यापिने नमः। ॐ सर्वशक्तिमते नमः। ॐ भक्तवत्सलाय नमः। ॐ भक्तप्रियाय नमः। ॐ वरदाय नमः। ॐ अभयप्रदाय नमः। ॐ मङ्गलाय नमः। ॐ शिवप्रियाय नमः। ॐ गौरेशाय नमः। ॐ पार्वतीपते नमः। ॐ उमानाथाय नमः। ॐ स्कन्दप्रीते नमः। ॐ गणनाथाय नमः। ॐ गणेशप्रीते नमः। ॐ गणाधिपाय नमः। ॐ प्रथमनाथाय नमः। ॐ गणाध्यक्षाय नमः। ॐ विश्वभानाय नमः। ॐ वृषाङ्काय नमः। ॐ सोमेश्वराय नमः। ॐ ओंकारस्वरूपाय नमः। ॐ प्रवणारूपाय नमः। ॐ सच्चिदानन्दाय नमः। ॐ चिदम्बराय नमः। ॐ शान्ताय नमः। ॐ शाश्वताय नमः। ॐ निर्मलाय नमः। ॐ निष्कालाय नमः। ॐ सकलाय नमः। ॐ सदाशिवाय नमः। ॐ ईश्वराय नमः। ॐ महेश्वराय नमः। ॐ देवेशाय नमः। ॐ आदिदेवाय नमः। ॐ त्रिलोकेनाथाय नमः। ॐ विश्वपालकाय नमः। ॐ परमात्मने नमः। ॐ कल्याणस्वरूपाय नमः। ॐ श्री शिवाय नमः। हर हर महादेव। ॐ शिवाय नमः। ॐ शङ्कराय नमः। ॐ महादेवाय नमः। ॐ शम्भवे नमः। ॐ रुद्राय नमः। ॐ हराय नमः। ॐ ईशानाय नमः। ॐ पशुपतये नमः। ॐ नीलकण्ठाय नमः। ॐ त्रिलोचनाय नमः। ॐ त्र्यम्बकाय नमः। ॐ उमापतये नमः। ॐ गिरीशाय नमः। ॐ गिरीश्वराय नमः। ॐ कैलाशपतये नमः। ॐ कैलाशनाथाय नमः। ॐ विश्वनाथाय नमः। ॐ काशी विश्वनाथाय नमः। ॐ गङ्गाधराय नमः। ॐ चन्द्रशेखराय नमः। ॐ जटाधराय नमः। ॐ कर्पदयारिणे नमः। ॐ दिगम्बराय नमः। ॐ भूतनाथाय नमः। ॐ भूतपतये नमः। ॐ भैरवाय नमः। ॐ आशुतोषाय नमः। ॐ भोलेनाथाय नमः। ॐ कृपानिधये नमः। ॐ दयानिधये नमः। ॐ करुणाकराय नमः। ॐ शूलपाणये नमः। ॐ पिनाकिने नमः। ॐ धनुवेने नमः। ॐ खड्वङ्गिने नमः। ॐ कपालिने नमः। ॐ नागभूषणाय नमः। ॐ भुजङ्गभूषणाय नमः। ॐ व्योमकेशाय नमः। ॐ मृत्युञ्जयाय नमः। ॐ कालेश्वराय नमः। ॐ कालकालाय नमः। ॐ महाकालाय नमः। ॐ त्रिपुरान्तकाय नमः। ॐ कामरायाय नमः। ॐ अन्धकारसुरसूदनाय नमः। ॐ दक्षयज्ञविनाशकाय नमः। ॐ वीरभद्रप्रियाय नमः। ॐ नटराजाय नमः। ॐ आदियोगिने नमः। ॐ योगेश्वराय नमः। ॐ योगिने नमः। ॐ महायोगिने नमः। ॐ तपस्विने नमः। ॐ सनातनाय नमः। ॐ आनन्दाय नमः। ॐ आनन्दाय नमः। ॐ अव्ययाय नमः। ॐ अच्युताय नमः। ॐ सर्वेश्वराय नमः। ॐ परमेश्वराय नमः। ॐ देवदेवाय नमः। ॐ जगदीश्वराय नमः। ॐ विश्वेश्वराय नमः। ॐ जगत्पतये नमः। ॐ सर्वात्मने नमः। ॐ विश्वरूपाय नमः। ॐ विश्वम्भराय नमः। ॐ सर्वज्ञाय नमः। ॐ सर्वव्यापिने नमः। ॐ सर्वशक्तिमते नमः। ॐ भक्तवत्सलाय नमः। ॐ भक्तप्रियाय नमः। ॐ वरदाय नमः। ॐ अभयप्रदाय नमः। ॐ मङ्गलाय नमः। ॐ शिवप्रियाय नमः। ॐ गौरेशाय नमः। ॐ पार्वतीपते नमः। ॐ उमानाथाय नमः। ॐ स्कन्दप्रीते नमः। ॐ गणनाथाय नमः। ॐ गणेशप्रीतये नमः। ॐ गणाधिपाय नमः। ॐ प्रथमनाथाय नमः। ॐ गणाध्यक्षाय नमः। ॐ वृषभानाय नमः। ॐ वृषाङ्काय नमः। ॐ सोमेश्वराय नमः। ॐ ओंकारस्वरूपाय नमः। ॐ प्रवणारूपाय नमः। ॐ सच्चिदानन्दाय नमः। ॐ चिदम्बराय नमः। ॐ शान्ताय नमः। ॐ शाश्वताय नमः। ॐ निर्मलाय नमः। ॐ निष्कालाय नमः। ॐ सकलाय नमः। ॐ सदाशिवाय नमः। ॐ ईश्वराय नमः। ॐ महेश्वराय नमः। ॐ देवेशाय नमः। ॐ आदिदेवाय नमः। ॐ त्रिलोकेनाथाय नमः। ॐ विश्वपालकाय नमः। ॐ परमात्मने नमः। ॐ कल्याणस्वरूपाय नमः। ॐ श्री शिवाय नमः। हर हर महादेव। ॐ शिवाय नमः। ॐ शङ्कराय नमः। ॐ महादेवाय नमः। ॐ शम्भवे नमः। ॐ रुद्राय नमः। ॐ हराय नमः। ॐ ईशानाय नमः। ॐ पशुपतये नमः। ॐ नीलकण्ठाय नमः। ॐ त्रिलोचनाय नमः। ॐ त्र्यम्बकाय नमः। ॐ उमापतये नमः। ॐ गिरीशाय नमः। ॐ गिरीश्वराय नमः। ॐ कैलाशपतये नमः। ॐ कैलाशनाथाय नमः। ॐ विश्वनाथाय नमः। ॐ काशी विश्वनाथाय नमः। ॐ गङ्गाधराय नमः। ॐ चन्द्रशेखराय नमः। ॐ जटाधराय नमः। ॐ कर्पदयारिणे नमः। ॐ दिगम्बराय नमः। ॐ भूतनाथाय नमः। ॐ भूतपतये नमः। ॐ भैरवाय नमः। ॐ आशुतोषाय नमः। ॐ भोलेनाथाय नमः। ॐ कृपानिधये नमः। ॐ दयानिधये नमः। ॐ करुणाकराय नमः। ॐ शूलपाणये नमः। ॐ पिनाकिने नमः। ॐ धन्विने नमः। ॐ खड्वङ्गिने नमः। ॐ कपालिने नमः। ॐ नागभूषणाय नमः। ॐ भुजङ्गभूषणाय नमः। ॐ व्योमकेशाय नमः। ॐ मृत्युञ्जयाय नमः। ॐ कालेश्वराय नमः। ॐ कालकालाय नमः। ॐ महाकालाय नमः। ॐ त्रिपुरान्तकाय नमः। ॐ कामरायाय नमः। ॐ अन्धकारसुरसूदनाय नमः। ॐ दक्षयज्ञविनाशकाय नमः। ॐ वीरभद्रप्रियाय नमः। ॐ नटराजाय नमः। ॐ आदियोगिने नमः। ॐ योगेश्वराय नमः। ॐ योगिने नमः। ॐ महायोगिने नमः। ॐ तपस्विने नमः। ॐ सनातनाय नमः। ॐ आनन्दाय नमः। ॐ आनन्दाय नमः। ॐ अव्ययाय नमः। ॐ अच्युताय नमः। ॐ सर्वेश्वराय नमः। ॐ परमेश्वराय नमः। ॐ देवदेवाय नमः। ॐ जगदीश्वराय नमः। ॐ विश्वेश्वराय नमः। ॐ जगत्पतये नमः। ॐ सर्वात्मने नमः। ॐ विश्वरूपाय नमः। ॐ विश्वम्भराय नमः। ॐ सर्वज्ञाय नमः। ॐ सर्वव्यापिने नमः। ॐ सर्वशक्तिमते नमः। ॐ भक्तवत्सलाय नमः। ॐ भक्तप्रियाय नमः। ॐ वरदाय नमः। ॐ अभयप्रदाय नमः। ॐ मङ्गलाय नमः। ॐ शिवप्रियाय नमः। ॐ गौरेशाय नमः। ॐ पार्वतीपते नमः। ॐ उमानाथाय नमः। ॐ स्कन्दप्रीते नमः। ॐ गणनाथाय नमः। ॐ गणेशप्रीते नमः। ॐ गणाधिपाय नमः। ॐ प्रथमनाथाय नमः। ॐ गणाध्यक्षाय नमः। ॐ वृषभानाय नमः। ॐ वृषाङ्काय नमः। ॐ सोमेश्वराय नमः। ॐ ओंकारस्वरूपाय नमः। ॐ प्रवणारूपाय नमः। ॐ सच्चिदानन्दाय नमः। ॐ चिदम्बराय नमः। ॐ शान्ताय नमः। ॐ शाश्वताय नमः। ॐ निर्मलाय नमः। ॐ निष्कालाय नमः। ॐ सकलाय नमः। ॐ सदाशिवाय नमः। ॐ ईश्वराय नमः। ॐ महेश्वराय नमः। ॐ देवेशाय नमः। ॐ आदिदेवाय नमः। ॐ त्रिलोकेनाथाय नमः। ॐ विश्वपालकाय नमः। ॐ परमात्मने नमः। ॐ कल्याणस्वरूपाय नमः। ॐ श्री शिवाय नमः। हर हर महादेव। ॐ शिवाय नमः। ॐ शङ्कराय नमः। ॐ महादेवाय नमः। ॐ शम्भवे नमः। ॐ रुद्राय नमः। ॐ हराय नमः। ॐ ईशानाय नमः। ॐ पशुपतये नमः। ॐ नीलकण्ठाय नमः। ॐ त्रिलोचनाय नमः। ॐ त्र्यम्बकाय नमः। ॐ उमापतये नमः। ॐ गिरीशाय नमः। ॐ गिरीश्वराय नमः। ॐ कैलाशपतये नमः। ॐ कैलासनाथाय नमः। ॐ विश्वनाथाय नमः। ॐ काशी विश्वनाथाय नमः। ॐ गङ्गाधराय नमः। ॐ चन्द्रशेखराय नमः। ॐ जटाधराय नमः। ॐ कर्पदयारिणे नमः। ॐ दिगम्बराय नमः। ॐ भूतनाथाय नमः। ॐ भूतपतये नमः। ॐ भैरवाय नमः। ॐ आशुतोषाय नमः। ॐ भोलेनाथाय नमः। ॐ कृपानिधये नमः। ॐ दयानिधये नमः। ॐ करुणाकराय नमः। ॐ शूलपाणये नमः। ॐ पिनाकिने नमः। ॐ धन्विने नमः। ॐ खड्वङ्गिने नमः। ॐ कपालिने नमः। ॐ नागभूषणाय नमः। ॐ भुजङ्गभूषणाय नमः। ॐ व्योमकेशाय नमः। ॐ मृत्युञ्जयाय नमः। ॐ कालेश्वराय नमः। ॐ कालकालाय नमः। ॐ महाकालाय नमः। ॐ त्रिपुरान्तकाय नमः। ॐ कामरायाय नमः। ॐ अन्धकारसुरसूदनाय नमः। ॐ दक्षयज्ञविनाशकाय नमः। ॐ वीरभद्रप्रियाय नमः। ॐ नटराजाय नमः। ॐ आदियोगिने नमः। ॐ योगेश्वराय नमः। ॐ योगिने नमः। ॐ महायोगिने नमः। ॐ तपस्विने नमः। ॐ सनातनाय नमः। ॐ आनन्दाय नमः। ॐ आनन्दाय नमः। ॐ अव्ययाय नमः। ॐ अच्युताय नमः। ॐ सर्वेश्वराय नमः। ॐ परमेश्वराय नमः। ॐ देवदेवाय नमः। ॐ जगदीश्वराय नमः। ॐ विश्वेश्वराय नमः। ॐ जगत्पतये नमः। ॐ सर्वात्मने नमः। ॐ विश्वरूपाय नमः। ॐ विश्वम्भराय नमः। ॐ सर्वज्ञाय नमः। ॐ सर्वव्यापिने नमः। ॐ सर्वशक्तिमते नमः। ॐ भक्तवत्सलाय नमः। ॐ भक्तप्रियाय नमः। ॐ वरदाय नमः। ॐ अभयप्रदाय नमः। ॐ मङ्गलाय नमः। ॐ शिवप्रियाय नमः। ॐ गौरेशाय नमः। ॐ पार्वतीपते नमः। ॐ उमानाथाय नमः। ॐ स्कन्दप्रीते नमः। ॐ गणनाथाय नमः। ॐ गणेशप्रीते नमः। ॐ गणाधिपाय नमः। ॐ प्रथमनाथाय नमः। ॐ गणाध्यक्षाय नमः। ॐ विश्वभानाय नमः। ॐ वृषाङ्काय नमः। ॐ सोमेश्वराय नमः। ॐ ओंकारस्वरूपाय नमः। ॐ प्रवणारूपाय नमः। ॐ सच्चिदानन्दाय नमः। ॐ चिदम्बराय नमः। ॐ शान्ताय नमः। ॐ शाश्वताय नमः। ॐ निर्मलाय नमः। ॐ निष्कालाय नमः। ॐ सकलाय नमः। ॐ सदाशिवाय नमः। ॐ ईश्वराय नमः। ॐ महेश्वराय नमः। ॐ देवेशाय नमः। ॐ आदिदेवाय नमः। ॐ त्रिलोकेनाथाय नमः। ॐ विश्वपालकाय नमः। ॐ परमात्मने नमः। ॐ कल्याणस्वरूपाय नमः। ॐ श्री शिवाय नमः। हर हर महादेव। ॐ शिवाय नमः। ॐ शङ्कराय नमः। ॐ महादेवाय नमः। ॐ शम्भवे नमः। ॐ रुद्राय नमः। ॐ हराय नमः। ॐ ईशानाय नमः। ॐ पशुपतये नमः। ॐ नीलकण्ठाय नमः। ॐ त्रिलोचनाय नमः। ॐ त्र्यम्बकाय नमः। ॐ उमापतये नमः। ॐ गिरीशाय नमः। ॐ गिरीश्वराय नमः। ॐ कैलासपतये नमः। ॐ कैलासनाथाय नमः। ॐ विश्वनाथाय नमः। ॐ काशी विश्वनाथाय नमः। ॐ गङ्गाधराय नमः। ॐ चन्द्रशेखराय नमः। ॐ जटाधराय नमः। ॐ कर्पदयारिणे नमः। ॐ दिगम्बराय नमः। ॐ भूतनाथाय नमः। ॐ भूतपतये नमः। ॐ भैरवाय नमः। ॐ आशुतोषाय नमः। ॐ भोलेनाथाय नमः। ॐ कृपानिधये नमः। ॐ दयानिधये नमः। ॐ करुणाकराय नमः। ॐ शूलपाणये नमः। ॐ पिनाकिने नमः। ॐ धन्विने नमः। ॐ खड्वङ्गिने नमः। ॐ कपालिने नमः। ॐ नागभूषणाय नमः। ॐ भुजङ्गभूषणाय नमः। ॐ व्योमकेशाय नमः। ॐ मृत्युञ्जयाय नमः। ॐ कालेश्वराय नमः। ॐ कालकालाय नमः। ॐ महाकालाय नमः। ॐ त्रिपुरान्तकाय नमः। ॐ कामरायाय नमः। ॐ अन्धकारसुरसूदनाय नमः। ॐ दक्षयज्ञविनाशकाय नमः। ॐ वीरभद्रप्रियाय नमः। ॐ नटराजाय नमः। ॐ आदियोगिने नमः। ॐ योगेश्वराय नमः। ॐ योगिने नमः। ॐ महायोगिने नमः। ॐ तपस्विने नमः। ॐ सनातनाय नमः। ॐ आनन्दाय नमः। ॐ आनन्दाय नमः। ॐ अव्ययाय नमः। ॐ अच्युताय नमः। ॐ सर्वेश्वराय नमः। ॐ परमेश्वराय नमः। ॐ देवदेवाय नमः। ॐ जगदीश्वराय नमः। ॐ विश्वेश्वराय नमः। ॐ जगत्पतये नमः। ॐ सर्वात्मने नमः। ॐ विश्वरूपाय नमः। ॐ विश्वम्भराय नमः। ॐ सर्वज्ञाय नमः। ॐ सर्वव्यापिने नमः। ॐ सर्वशक्तिमते नमः। ॐ भक्तवत्सलाय नमः। ॐ भक्तप्रियाय नमः। ॐ वरदाय नमः। ॐ अभयप्रदाय नमः। ॐ मङ्गलाय नमः। ॐ शिवप्रियाय नमः। ॐ गौरेशाय नमः। ॐ पार्वतीपते नमः। ॐ उमानाथाय नमः। ॐ स्कन्दप्रीते नमः। ॐ गणनाथाय नमः। ॐ गणेशप्रीते नमः। ॐ गणाधिपाय नमः। ॐ प्रथमनाथाय नमः। ॐ गणाध्यक्षाय नमः। ॐ विश्वभानाय नमः। ॐ वृषाङ्काय नमः। ॐ सोमेश्वराय नमः। ॐ ओंकारस्वरूपाय नमः। ॐ प्रवणारूपाय नमः। ॐ सच्चिदानन्दाय नमः। ॐ चिदम्बराय नमः। ॐ शान्ताय नमः। ॐ शाश्वताय नमः। ॐ निर्मलाय नमः। ॐ निष्कालाय नमः। ॐ सकलाय नमः। ॐ सदाशिवाय नमः। ॐ ईश्वराय नमः। ॐ महेश्वराय नमः। ॐ देवेशाय नमः। ॐ आदिदेवाय नमः। ॐ त्रिलोकेनाथाय नमः। ॐ विश्वपालकाय नमः। ॐ परमात्मने नमः। ॐ कल्याणस्वरूपाय नमः। ॐ श्री शिवाय नमः। हर हर महादेव। ॐ शिवाय नमः। ॐ शङ्कराय नमः। ॐ महादेवाय नमः। ॐ शम्भवे नमः। ॐ रुद्राय नमः। ॐ हराय नमः। ॐ ईशानाय नमः। ॐ पशुपतये नमः। ॐ नीलकण्ठाय नमः। ॐ त्रिलोचनाय नमः। ॐ त्र्यम्बकाय नमः। ॐ उमापतये नमः। ॐ गिरीशाय नमः। ॐ गिरीश्वराय नमः। ॐ कैलाशपतये नमः। ॐ कैलाशनाथाय नमः। ॐ विश्वनाथाय नमः। ॐ काशी विश्वनाथाय नमः। ॐ गङ्गाधराय नमः। ॐ चन्द्रशेखराय नमः। ॐ जटाधराय नमः। ॐ कर्पदयारिणे नमः। ॐ दिगम्बराय नमः। ॐ भूतनाथाय नमः। ॐ भूतपतये नमः। ॐ भैरवाय नमः। ॐ आशुतोषाय नमः। ॐ भोलेनाथाय नमः। ॐ कृपानिधये नमः। ॐ दयानिधये नमः। ॐ करुणाकराय नमः। ॐ शूलपाणये नमः। ॐ पिनाकिने नमः। ॐ धनुवेने नमः। ॐ खड्वङ्गिने नमः। ॐ कपालिने नमः। ॐ नागभूषणाय नमः। ॐ भुजङ्गभूषणाय नमः। ॐ व्योमकेशाय नमः। ॐ मृत्युञ्जयाय नमः। ॐ कालेश्वराय नमः। ॐ कालकालाय नमः। ॐ महाकालाय नमः। ॐ त्रिपुरान्तकाय नमः। ॐ कामरायाय नमः। ॐ अन्धकारसुरसूदनाय नमः। ॐ दक्षयज्ञविनाशकाय नमः। ॐ वीरभद्रप्रियाय नमः। ॐ नटराजाय नमः। ॐ आदियोगिने नमः। ॐ योगेश्वराय नमः। ॐ योगिने नमः। ॐ महायोगिने नमः। ॐ तपस्विने नमः। ॐ सनातनाय नमः। ॐ आनन्दाय नमः। ॐ आनन्दाय नमः। ॐ अव्ययाय नमः। ॐ अच्युताय नमः। ॐ सर्वेश्वराय नमः। ॐ परमेश्वराय नमः। ॐ देवदेवाय नमः। ॐ जगदीश्वराय नमः। ॐ विश्वेश्वराय नमः। ॐ जगत्पतये नमः। ॐ सर्वात्मने नमः। ॐ विश्वरूपाय नमः। ॐ विश्वम्भराय नमः। ॐ सर्वज्ञाय नमः। ॐ सर्वव्यापिने नमः। ॐ सर्वशक्तिमते नमः। ॐ भक्तवत्सलाय नमः। ॐ भक्तप्रियाय नमः। ॐ वरदाय नमः। ॐ अभयप्रदाय नमः। ॐ मङ्गलाय नमः। ॐ शिवप्रियाय नमः। ॐ गौरेशाय नमः। ॐ पार्वतीपते नमः। ॐ उमानाथाय नमः। ॐ स्कन्दप्रीते नमः। ॐ गणनाथाय नमः। ॐ गणेशप्रीते नमः। ॐ गणाधिपाय नमः। ॐ प्रथमनाथाय नमः। ॐ गणाध्यक्षाय नमः। ॐ विश्वभानाय नमः। ॐ वृषाङ्काय नमः। ॐ सोमेश्वराय नमः। ॐ ओंकारस्वरूपाय नमः। ॐ प्रवणारूपाय नमः। ॐ सच्चिदानन्दाय नमः। ॐ चिदम्बराय नमः। ॐ शान्ताय नमः। ॐ शाश्वताय नमः। ॐ निर्मलाय नमः। ॐ निष्कालाय नमः। ॐ सकलाय नमः। ॐ सदाशिवाय नमः। ॐ ईश्वराय नमः। ॐ महेश्वराय नमः। ॐ देवेशाय नमः, ॐ आदिदेवाय नमः, ॐ त्रिलोकेनाथाय नमः, ॐ विश्वपालकाय नमः, ॐ परमात्मने नमः, ॐ कल्याणस्वरूपाय नमः, ॐ श्री शिवाय नमः। हर हर महादेव।